मण्डलधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधिवीधिगुणसाभरणसत्त्वनिधितत्त्वनिधिभक्तिगुणपूर्ण श्रीशैलपूर्णगुणवशं वद परमपुरुषकृपापूर विभ्रमदतुङ्गशृङ्गगलद्गगनगङ्गासमालिङ्गितस्य सीमातिगगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामायतवनसीमापरिवृत विशङ्कटतटनिरन्तरविजृम्भितभक्तिरस निर्झरानन्तार्याहार्य।